जरुकिलो प्रतिष्ठानस्य पदाधिकारिणः अस्माकम् आचार्यवर्याः सर्वप्रथमम् अहं सर्वेभ्यः पदाधिकारिवर्येभ्यः अस्माकं गुरुवर्येभ्यश्च यैः यदिने एव मां सूचितं एतादृशः कार्यक्रमः अद्य वर्तते तत्र भवता तत्र आगन्तव्यमिति मया सहर्षेण स्वीकृतः यतोहि एतादृशकार्यक्रमेण मया जरोक्लुप्रतिष्ठानस्य विषये श्रुतमासीत् अनेन संस्थानेन महान् सङ्कल्पः कृतः वर्तते इति संस्कृतभाषायाः प्रचारे तन्माध्यमेन च तत्र अन्तर्निहितानि रत्नानि गूढरत्नानि ये वर्तन्ते तेषां ज्ञानं संस्कृतभाषाम् अन्तरेण नैव सम्भवति अतः तदर्थं प्रथमं संस्कृतं प्रति सर्वेषाम् अभिरुचिः आवश्यकी भाषाज्ञानं यदा भवति तदा एव तद् निहितं गूढम् अन्तर्वस्तु यद् रत्नं भवति तत् प्राप्तुम् अस्माभिः शक्यते इति धिया अनेन प्रतिष्ठानेन कतिपयदिनेभ्यः पूर्वम् एव संस्कृतभाषाकक्षा सञ्चालिता तत् श्रुत्वा मे मनः मोदते धन्यवादमपि विज्ञापयामि एतदर्थम् अद्य मह्यं सदाचारविषये किञ्चित् वक्तव्यमिति एतैः आचार्यवर्यैः संसूचितं तद्विषये यावत् किञ्चित् अहं यावत् जानामि तद्विषये किञ्चित् भवताम् अग्रे पुरस्तात् सम्पुस्थापयामि अत्र भवन्तः केचन संस्कृतं जानन्ति केचन नैव जानन्ति स्युः यदि मध्ये काचन शङ्का भवतां भवति संस्कृतभाषाया कथ्य उच्यमाने किञ्चित् न ज्ञायते चेत् मध्ये मध्ये भवन्तः प्रष्टुं शक्नुवन्ति पुनः तस्य अस्माभिः निराकरणं क्रियते स्पष्टीक्रियते सामान्यतः सदाचारः इति विषयः मह्यं अत्र प्रदत्तः वर्तते भवन्तः सर्वेपि जानन्ति सदाचारः सामान्यलोकभाषायाम् अपि सदाचारः कः इति प्रायः सर्वैः ज्ञायते सज्जनानां सताम् आचारः सदाचारः इति तस्य व्युत्पत्तिः प्रथमं सदाचारशब्दस्य व्युत्पत्तिं कुर्मः पुनः सदाचारः सदाचारस्य कियत् महत्त्वं वर्तते सदाचारस्य आवश्यकता का सदाचारस्य अभावे देशस्य समाजस्य परिवारस्य च स्वस्य च का अवस्था भविष्यति एतद्विषये किञ्चित् विचारं कुर्मः सामान्यतः अहं सदाचारशब्दस्य व्युत्पत्तिप्रदर्शनपूर्वकं किञ्चित् विषयम् अग्रे प्रस्तौमि सदाचारः इत्युक्ते सताम् आचारः सदाचारः आचारः सामान्यं क्रिया इत्युच्यते संस्कृतभाषायाम् एवं वर्तते सद्भिः विद्वद्भिः यद् आचर्यते सः सदाचारः सताम् आचारः सदाचारः एवमपि अस्य व्युत्पत्तिः भवति अस्य अर्थः भवति सद्भिः आचार्यमाणः व्यवहारः सदाचारः सामान्यतः क्रिया इति अस्माभिः वक्तुं शक्यते आचारविषये अस्माकं विदुषां ऋषिवर्याणां महर्षिकल्पानां दृष्टिः वर्तते
आचारः प्रथमो धर्मः इति. धर्मं विना अस्माकं मनुष्याणां प्राणिनां कस्यापि गतिः नास्ति. अस्माभिः श्रेयः प्राप्तव्यं चेत्, अस्माकं कल्याणं यदि अस्माभिः इष्यते चेत्, सर्वैरपि इष्यते चेत् सर्वप्रथमं धर्मः आश्रयणीयः. धर्मं विना प्राणिनां गतिः नास्ति, अस्माकं श्रेयः नास्ति इति महतां उदात्तः विचारः आसीत्. अतः तैः मनसि कृते किम् उक्तम्? आचारः प्रथमो धर्मः. सामान्यतः अस्माभिः उच्यते ज्ञानं सर्वाधिकं श्रेष्ठम्, अर्थः सर्वाधिकं प्रयोजनवत्. अर्थं विना मनुष्याणां मनुष्याणां सर्वेषाम् अस्माकमपि व्यवहारो नैव चलति. सर्वप्रथमम् अर्थः आवश्यकः. अतः अर्थस्य महिमा सर्वातिशायी वर्तते इति सर्वे उच्यते. परन्तु अस्माकं ये ऋषयः परमर्षयः आसन्, तैः उक्तम् अर्थस्य तावत् महत्त्वं नास्ति, न वा केवलस्य ज्ञानस्य. अत एव उक्तं ज्ञानं क्रिया, ज्ञानं भारः क्रियां विना. क्रियाशब्देन आचारस्यैव लक्षणम् इत्युक्ते तेन तदेव इङ्गितम्. यदि ज्ञानसम्पन्नः पुरुषोऽपि अस्ति, प्राणी वर्तते चेदपि, यदि सः आचारे नैव निष्ठावान् अस्ति, सः सम्यक् आचारवान् नैव अस्ति, सम्यक् नैव आचरते सः चेत् तस्य ज्ञानं व्यर्थं वर्तते. अतः सर्वप्रथमो धर्मः आचारः. आचारप्रथमो धर्मः श्रुत्युक्तः स्मार्त एव च. श्रुतिमूलको धर्मो वा भवतु, स्मार्तमूलको वा धर्मो भवतु, इत्युक्ते स्मृतिषु उक्तः धर्मो वा भवतु, स्मृतिशास्त्रेषु श्रुतिशास्त्रेषु वा उक्तो धर्मो भवतु, सः धर्मः एव आचारः, स एव प्रथमो धर्मः इति तत्र प्रतिपादितम्. मध्ये काचन शङ्का अस्ति चेत् भवद्भिः प्रष्टुं शक्यते, न ज्ञाने चेदपि प्रष्टुं शक्यते. पुनः अहं स्पष्टयामि. आचारदृष्ट्यैव ये विद्वांसः ये स्वस्य इन्द्रियाणि स्वीय इन्द्रियाणि वशीकृत्य सर्वेभ्यः प्राणिभ्यः समरूपेण व्यवहारं कुर्वन्ति ते सज्जनाः भवन्ति. तेषां यः आचारव्यवहारः दृश्यते स एव सदाचारशब्दस्य सदाचारो भवति इति लोके सामान्य सदाचारशब्दस्य अर्थः इति अस्माभिः ज्ञातुं शक्यते. एतादृशसदाचारेण युक्तः मनुष्यः एव वस्तुतः धर्मात्मा, विनयी, ज्ञानी च भवति. अतैव उच्यते तद्विषये, एतद्देशप्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः. यैः महर्षिभिः तपोपूतैः यादृशव्यवहारः कृतः, तम् एव व्यवहारम् अस्माभिः अनुसर्तव्यं, तदेव अस्माभिः कर्तव्यं. यतोहि स एव सदाचारः. नो चेत् अस्माभिः स्वमनसा क्रियते चेत् सः सदाचारो भवितुं न शक्नोति. अत एव आचारविषये उच्यते, आचारः श्रुत्यनुसारी अथवा धर्मशास्त्रानुसारी भवितव्यः आचारः. श्रुत्यनुसारी अपि नास्ति, धर्मशास्त्रानुसारी अपि नास्ति. यदि तादृशः व्यवहारः अस्माभिः क्रियते, तादृशः आचारः यदि अस्माभिः सम्पाद्यते,
त्रिशः आचारः न सदाचार पदेन स केवल आचारः स दुराचारः अपि भवितुं शक्नोति कदाचित् यदि स्मृतिपथं विहाय अन्यत्र गत्वा आचारः सम्पाद्यते धर्मशास्त्रपथं विहाय धर्मपथं विहाय पन्थानं विहाय यदि अस्माभिः आचारः सम्पाद्यते चेत् सः दुराचारकोटोपि आगन्तुं शक्नोति अतः श्रुत्यनुसारी क्रिया धर्मानुसारी च या क्रिया पूर्वैः पूर्वजैः सम्पादिता सा क्रिया आचारः सैव अस्माभिः अनुवर्तितव्यः यः सदाचारम् अनुसेवते तस्यैव वास्तविकी उन्नतिः भवति यः सदाचारं पालनं करोति तस्यैव देशस्य उन्नतिः भवति न केवलं देशस्य ये पदाधिकारिणः भवन्ति तेऽपि यदि सदाचारं नैव पालयन्ति चेत् देशस्य का गति दुर्गति भवति समाजे विद्यमानः प्रमुखः यदि सदाचारं न पालयति तमेव सर्वे अनुकुर्वन्ति पुनः समाजस्य का गतिः एवमेव परिवारसदस्य विद्यमानः यः अग्रजः अभिभावको भवति सः सदाचारं नैव पालयति चेत् तस्य का गतिः परिवारस्य पतनं भवति यतोहि सर्वेपि सदैव स्वकीयम् अग्रजं पूर्वजं पश्यन्ति अतः पूर्वजैः क्रियमाणः यः सदाचारः सः सर्वैः अनुसर्तव्यः अतः सदाचारस्य महती महिमा वर्तते सदाचारविषये भिन्नेषु तत्तत् शास्त्रेषु तत्र महिमा गीयते उच्यते विशेषतः तत्र मनुस्मृतमपि उक्तं वेदोऽखिलो धर्ममूलं स्मृतिशीले च तद्विदाम् आचारश्चैव साधूनाम् आत्मनः तुष्टिरेव च एवं श्लोकाः आगच्छन्ति तत्प्रशंसायाम् आचारहीनं न पुनन्ति वेदाः इति वेदाः अपि आचारहीनं पुरुषं न पूजयन्ति आचारात् अन्यच्च किं भवति आचारालभते आयुः सदाचारसम्पन्नस्य पुरुषस्य आयुः वर्धते इति श्रुत्या उच्यते यः सदाचारसम्पन्नो भवति तस्य आयुः अपि वर्धते तादृशं सामर्थ्यं वर्तते तस्मिन् आचार्ये अतः सर्वे सदाचारः अनुसर्तव्यः अस्माकं शास्त्रे च वस्तुतः सदाचारविषये किञ्चित् अहं पृथक् मनसि यद्वर्तते तत् कथयामि सदाचारविषये वस्तुतः सदाचारस्य सम्बन्धः ब्रह्मचर्येण सह कृतः वर्तते एवं मया अनुभूयते किमर्थं सदाचारः सदाचारः इत्युच्यते इति चेत् शास्त्रं कथयति ऐहिकसिद्धे इहलोकस्य अर्थस्य सिद्धे प्राप्तव्या वर्तते चेत् अथवा पारलौकिक अर्थस्य सिद्धे प्राप्तव्या वर्तते चेदपि सदाचारः सर्वप्रथमं सर्वैः आश्रयणीयः विना सदाचारेण इहलोकस्य अर्थस्य सिद्धिः अपि न भवति पारलौकिक अर्थस्य मन्ये के जनाः अध्यात्मशास्त्रेषु ये विश्वासं नैव कुर्वन्ति ते पारलौकिकबुद्धिं तेषां न स्यात् किन्तु ऐहलौकिक अर्थस्तु सर्वैरपि स्वीकर्तव्यं किल सर्वेषाम् अपि कृते ऐहलौकिक अर्थः आवश्यकः अर्थं विना तु कस्यापि जीवनं नैव प्रचलति किल ये तपोनिष्ठाः ऋषयः सन्ति तु पारलौकिकमपि अर्थं जानन्ति स्म पारलौकिकः अपि कश्चन पदार्थः वर्तते अयं जीवः
यावज्जन्म मात्रं न भवति शरीर त्यागानन्तरं पुनः वितिष्ठति पुनः परलोकं च गच्छति। तत्रापि नानाविधानि कष्टानि अनुभाव्यानि भवन्ति जीवैः। तदर्थं पारलौकिक अर्थः अपि अस्माभिः सम्पादनीय चेत् तदर्थमपि सदाचारः सदाचारे अस्माभिः वर्तितव्यं स्थातव्यम्। अतः तद्दृष्ट्या तर्हि उच्यते पारलौकिक अर्थस्य सदाचारस्य पालने पालनेन ऐहिक इहलोकस्य पारलौकिक अर्थस्य च सिद्धिः भवति इति शास्त्राणाम् उद्घोषः वर्तते। तर्हि कर्तव्यं किम् अस्माभिः, का नीतिः आश्रयणीया, कथमस्माभिः सदाचारः अयं सदाचारः अयं च दुराचारः अयं च कर्तव्यः अयं च कर्तव्यः कथं ज्ञेयम् इति तत्र शास्त्रे निर्देशः कृतः वर्तते। सत्यं वद, धर्मं चर, स्वाध्यायप्रवचनाभ्यां न प्रमदितव्यम्, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, एवं विधाने बहव्यः सूक्तयः वर्तन्ते। अतः शास्त्रं दृष्ट्वा अस्माभिः किं कथयति, मातृदेवो भव, स्वस्य मातुः सेवा सदा कर्तव्या, यतोहि देवतासु ज्येष्ठा प्रथमा च देवता माता इति अस्माभिः यत् उच्यते किल, देवता उपरि लोके वर्तन्ते स्वर्गलोके वर्तन्ते इति, तत् त्यजतु। माता अस्ति चेत् देवता चेत् देवः इति कश्चन वर्तते, देवता इति कश्चन वर्तते चेत् माता, तस्य सेवा एव अस्माकं धर्मः। तत्पश्चात् पितृदेवो भव, पितुः सेवा कर्तव्या, पितुः आज्ञा पालनीया, पित्रा यद् मार्गं निर्दिष्टं यद् सूचितं तस्मिन् पथि अस्माभिः गन्तव्यं, तद्विहाय अन्यत्र गम्यते चेत् कदाचित् पतनं भवेत् अस्माकम्। अतः माता सर्वप्रथमं गुरुः, प्रथमो गुरु माता, ततः पिता, ततः आचार्यः शिक्षकः, यदस्माभिः भाषायाम् उच्यते इदानीं शिक्षकः, आचार्यस्तु गुरुकुले भवति किल, नो चेत् अस्माभिः आचार्यः आचार्य इति नोच्यते, शिक्षकः इति उच्यते। एवमेव स्वाध्यायप्रवचनाभ्यां न प्रमदितव्यम् इति, स्वाध्याय सदा कर्तव्यः, प्रवचनं च सदा कर्तव्यं। प्रवचनम् इत्युक्ते स्वस्य आत्मनः तुष्टि स्वाध्यायः, परस्य आत्मनः तुष्ट्यर्थम्, अन्यस्य हितार्थं प्रवचनम्। सर्वे जनाः न जानन्ति किल शास्त्रम्, अतः हिताहितमपि न जानन्ति, तदर्थं ये हिताहितचिन्तनं कर्तुं न शक्नुवन्ति तेभ्यः ये ज्ञातारः सन्ति तैः प्रवचनं कर्तव्यम्। प्रवचनेन तेषां सद्गतिः भवेत्, सद्गतिः स्यात्। दुराचारिणस्योचेत् सत्पथम् आगच्छेयुः, पुनः तेषां शनैः शनैः कल्याणं भवेत्, तेन आचारस्य सान्निध्यं प्राप्तं भवेत् प्राप्नुयात्, पुनः तस्य गतिः समीचीना भवेत्, इहलोकस्य स्थितिः अपि समीचीना भवेत्, पारलौकिक अर्थस्य च सिद्धिः भवेत्। अतः
अस्माभिः एते सर्वे संसेव्याः संसेव्याः स्वाध्यायः न त्यक्तव्यः प्रवचनं च न त्यक्तव्यम्। पुनश्च सत्येन सदा वर्तितव्यम्, सत्यं वद, मिथ्यावाचनं कदापि अस्माभिः नैव कर्तव्यम्, मिथ्या कथनमपि दुराचारः। यदा स्वस्य किमपि प्रयोजनं न सिध्यति तदा मिथ्या उच्यते, स्वस्य प्रयोजनसम्पादनार्थं मिथ्याकथनम्, एवं वदति किल। अतः सत्यस्य आश्रयणं सर्वैः कर्तव्यम्, तदनन्तरमेव धर्मः, धर्मस्य सिद्धिः सत्येन विना धर्मस्य सिद्धिः अपि न भवति। अतः प्रथमं धर्मं चर इति नोक्तम्, सत्यं वद तदनु धर्मं चर, यतोहि धर्मणि चरणमपि तदैव सार्थकं भवति यदा सत्यपथि वर्तते। मिथ्यावचनं वक्ति पुनः धर्मं करोति इव प्रतिभाति, तत्तु इदानीम् अस्माभिः चेत् नाटक करोति, नाटक गर्दैछ, ढोङ गर्दैछ भन्छन् हामी नेपालीमा पनि, त्यस्तो हुन्छ। सत्यपथि यः वर्तते स एव धर्मपथि अपि गन्तुं शक्नोति। क्रमः स सत्यं वद तदनन्तरं धर्मं चर, चर एवम्। एतादृशाः तत्र विचाराः शास्त्रेषु प्रदर्शिताः वर्तन्ते, एतादृशः मार्गः प्रदर्शितः वर्तते। तं शास्त्रम् आदाय एव अस्माभिः सर्वैः वर्धितव्यं भवति। तर्हि कार्याकार्यविषये शास्त्रम् एव प्रमाणं भवति इति अस्माकं विश्वासः वर्तते। गीतायां श्रीकृष्णः अपि भगवान् श्रीकृष्णोऽपि वदति, कार्य तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यौ व्यवस्थितौ, किं कार्यं किम् अकार्यं, किं समीचीनं किम् असमीचीनं, किं कर्तव्यं किम् अकर्तव्यं, किं हेयं किं ग्राह्यम्, अस्मिन् विषये शास्त्रमेव प्रमाणं सर्वेषां कृते। अतः शास्त्रं स्वीकृत्य अस्माभिः वर्तितव्यं भवति। सदाचारविषये अपि एवमेव वर्तते, महाजनो येन गतः स पन्था, येन पथा महाजनाः गच्छन्ति स एव पन्था अस्माकमपि पन्था। यदि तत्पथि वयं वर्तामहे तर्हि वयं सदाचारमार्गे स्मः इति विश्वासं कुर्वन्तु।